शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। श्रीमात्रे नमः। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति। तनीयां सम्पांसुं तव चरणपङ्केरुहभवं विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलं। वहत्येनं सौरिः कथमपि सहस्रेण शिरसां हरः संक्षुध्यैनं भजति बसितो धूलनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिजरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलदौ निमग्नानां दंष्ट्रामुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्यामभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया। भयात्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननी पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत्। स्मरोऽपि त्वां नत्वा लेहेन वपुषा मुनीनामप्यन्तः प्रभवति मोहाय महतां। धनुपौष्पौ मौर्वी मधुकरमयी पञ्चविसिकाः वसन्तः सामन्तो मलयमरुदायोदनरदः। तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते। क्वणत्काञ्चीधाम करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतसरश्चन्द्रवदना। धनुर्बाणान् पाशं शृणिमपि दधाना करतलैः पुरस्तादास्तां नः पुरमधितुराहो पुरुषिका। सुधा सिन्धोर्मध्ये पाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे। स्वाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः
कतिचन चिदानन्दलहरीं महीमूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वादिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपदं सहस्रारे पद्मे सहरहसि पथ्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमध्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरपि मूलप्रकृतिभिः द्वसुदलकलास्रत्रिवलया चिकेकाभिः सार्धं तव शरणकोणा परिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकोत्सुक्या दमरललनायान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिससायुज्य पदवीं नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति सतसः गलद्वेणीबन्धाः कुचकलशविस्रस्तसिचयाः हठात्रुच्चत्काञ्चो विगलितदुकूला युवतयः क्षितौ षट्पञ्चाशद्वि समधिकपञ्चाशदुदके हुतासे द्वाषष्टिश्चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशन् मनसि च चतुष्षष्टिरिति ये मयूकास्तेषां मप्युपरि तव पादाम्बुजयुगं शरज्योत्स्ना शुद्धां टमकुटां वरत्रासत्राण स्फटिकगुटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्ष मधुरिमधुरीणाः पणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चि प्रेयस्या स्तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममे शशिमणिशिलाभङ्गरुचिभिः वसिन्याद्याभिस्त्वां सहजननि संचिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणिश्रीशरणिभिः दिवं सर्वामुर्वी मरुणिमनिमग्नां स्मरति यः भवन्तस्यत्रस्य ध्वनहरिणशालीननयनाः सहोर्वस्यावस्याः कतिकतिन गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमदस्तस्य तददो हरार्धं ध्यायेद्यो हरमहिषिते मन्मदकलां ससत्यः संक्षोभं नयति वनिता इत्यतिलघु
त्रिलोकीमप्यासु भ्रमयति रवीन्दुस्तनयुगां किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि मादत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्तादिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया कातन्वीं तपनशशि वैश्वानरमयीं निषण्णां षण्णामप्युपरि तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तो ददति परमानन्दलहरीं भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदेव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदां वपुरपरितृप्तेन मनसा शरीरार्धं शम्भो रपरमपि शङ्केरुतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटं जगत्सूते धाता हरिरवति रुद्रक्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्थिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्यः क्षणचलितयोर्ब्रूलतिकयोः त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तदा हि त्वत्पादोद्वहन पीठस्य निकटे स्थिता हेते सस्वन् मुकुलितकरोत्तं समकुटाः विरिञ्चि पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनासो भजति धनदो याति निधनं पितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्यक्रमण सनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायस्तव भवतु यन्मे विलसितं सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणीं विपद्यन्ते विश्वे विदिशतमखमुखा विश यच्छ्वेलं कबलितवतः कालकलना न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा ह्रीटं वैरिञ्चं परिहरपुरकैटबबिदः कठोरे कोटीरे स्खलसि जहि जम्भारिमकुटं प्रणम्ये श्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिर्गृणिभिरणिमाद्याभिरभितः निषेव्ये नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृणयतः महासंवर्ताग्निर्विरचयति नीराजनविधिं
चतुष्षष्ठ्यातन्त्रैः सकलमतिसन्धाय भुवनं स्थितः तत्तत्सिद्धि प्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्ध पुरुषादैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदं शिवशक्तिकामः क्षितिरधरविसीतकिरणः स्मरोऽहं सशक्रस्तधनु च परामारहरयाः अमीरिल्लेकाभिस्तिस्रुभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् निर्लक्ष्मीं त्रितयमिदमादौ तव मनोः निदायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां दन्तामणि गुणनिबद्धाक्षबलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतदाराहुतिशतैः शरीरत्वं शम्भोः शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषी जयमुभयसाधारणतया स्थितसम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारधिरसि त्वम् आपस्त्वं भूमिस्त्वयि परिणतायां नहि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृशे तवाज्ञाचक्रस्तं तपनशशिकोटिच्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनामभिषये लोके निवसति हि बालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि समानव्यवसितां ययोः कार्याय शेषिकिरणसारूप्यशरणे विधूतां तद्वान्ता विलसति चकोरीव जगति समुन्मीलत्संवित् स्वादिष्टाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं ताञ्च समयां यदा लोके लोकान् दहति महती क्रोधकलिते दयाद्राया दृष्टि शिशिरमुपचारं रचयति तटित्वं त्वं शक्त्या तिमिरपरिपन्ति स्फुरणया स्फुरन्नानारत्नाभरण परिणतेन्द्रधनुषं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनं रे मूले सह समयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्या मुदयविधिमुद्दिश्य दयया सनादाभ्यां जज्ञे जनकजननीमज्जगदिदं गतैर्माणिक्यत्वं गगनमणिभिस्सान्द्रघटितं
किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः चूरणसबलं चन्द्रसकलं धनुसौ नासीरं किमिति न दिशणां धुनोतु ध्वान्तं घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसस्तस्मिन् मन्ये वलमधनवाटी विटपिनां तनोतु क्षेमं नस्तव वदन सौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरा द्विषां बृन्दैर्बन्धीकृतमिव हीनार्ककिरणम् अराळै स्वाभाव्या दलिकलभस परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचि किञ्चल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहनचक्षुर्मधुलिहः ललाटं लावण्य च्युतिविमलमाभाति तव यत् तन्मन्ये मकुटघटितं चन्द्रसकलं विपर्यासन्न्यासा धुभयमपि सम्भूय च मितः सुधालेपस्यूतिः परिणमतिराकाहिमकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिने त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्ये तरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्ठौ च स्थगयति आन्तरमुमे अनसूते सव्यं तव नयनमार्कात्मकतया त्रिया मां वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दरदलितहेमाम्बुजरुचिः समादत्ते सन्ध्यां दिवसनिशयोरन्तरचरीम् स्फुटरुचिरयोध्याकुवलयैः कृपाधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भ स्तबकमकरन्दैकरसिकं कटाक्षव्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गा दलिकनयनं किञ्चिदरुणं शिवे शृङ्गारार्द्रा तदितरजने कुश्चन परा नरोषा गङ्गायां गिरिसचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजयिनी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गरुत इव पक्ष्माणि ददति पुराम्बेतुश्चित्तः प्रसमरसनिद्रावणफले इमे नेत्रे गोत्रा धरपतिकुलोत्तं सकलिके तव कर्णाकृष्टा स्मरसरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाजनतया विभाति त्वन्नेत्र त्रितयमिदमीशानदयिते
पुनः स्रष्टुं देवान् द्रुहिणहरिरुद्रानुपरतान् रजः सत्त्वमपि गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपरादीनहृदये दयामित्रैर्नेत्रैररुणधवलश्यामरुचिभिः नदः सोनो गङ्गा तपनतनयेति ध्रुवमयं त्रयाणां तीर्थानामुपनयसि सम्भेदमनगं निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तमेत्याहुः सन्तो धरणिधरराजन्यतनये त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवापन्नाकर्णे जपनयन पैशून्यचकिताः निलीयन्ते तोये नियतमनिमेषाः सफरिकाः इयं च श्रीरब्धच्छदपुटकवाटं कुवलयं जहाति प्रत्यूषे निशि च विघटय्य प्रविशति दरितलितनीलोत्पलरुचा दवीयां संदीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हर्ण्ये वा समकरनिपातो हिमकरः अराळं ते पाळी युगलमगराजन्यतनये न केशामादत्ते कुसुमशरकोदण्डकुतुकं तिरश्चीनो यत्र श्रवणपदमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति सरसन्धानधिषणां स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्यद्रुह्यत्यवनिरदमर्केन्दुचरणं महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्याः सूक्ति प्रमृतलहरी कौशलहरीः पिबन्त्या सर्वाणि श्रवणचुलुकाभ्यामविरलं चमत्कारश्लाघ चलितशिरसः कुण्डलगणो ते असौ नासा वंशस्त्वजपटे गदीयोर्हेदीयः फलतु फलमस्माकमुचितं वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः प्रकृत्या रक्तायास्तव सुदति दन्तच्छदरुचेः प्रभक्षे सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्ब प्रतिफलनरागादरुणितं तुलामध्यारोढुं कथमिव न लज्जेत कलया स्मितश्चोत्स्नाजालं तव वदन चन्द्रस्य पिबतां चकोराणामासी दतिरसतया चञ्चुजडिमा अतस्ते सीतांसो रमृतलहरीराम्लरुचयः पिबन्ति स्वच्छन्दं निसि निसि भृशं काञ्चिकतया अविश्रान्तं पथ्युर्गुणगणकथाम्रेडन जपा जपा पुष्पश्छाया तव जननि जिह्वा जयति सा यदग्रासीनायाः स्फटिकदृशदच्छविमयी
सरस्वत्या मूर्तिः माणिक्यवपुषा नपुंसकशिरस्त्रैः कवचिभिः निवृत्तैः चण्डांस त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविसितकर्पूरशकलाः विलीयन्ते मातस्तव वदन ताम्बूलकबलाः चागायन्ति विविधमपदानं पशुपतेः त्वया वक्ते वक्तुं चलितशिरसा साधुवचने तदीयैर्माधुर्यैरपलपिततन्त्रीकलरवां निजां वीणां वाणी निचुलयति चोलेन निवृतं करग्रेण स्पृष्टं दुहिनगिरिणावश्चलतया गिरिशे लोदस्तं मुहुरधरपानाकुलतया करग्राह्यं शम्भो मुखमुकुरवृन्तं गिरिसुते कदंकारं भुजाश्लेषा नित्यं पुरदमयितुः कण्टकवती तव ग्रीवा धत्ते मुखकमलनाडश्रियमियं स्वतः श्वेतः काला गुरु बहुलजम्बालमलिना मृणाली लालित्यं वहति यददोहारलतिका गले रेखास्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानन्द प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविध मधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते मृणाली मृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिज भवस्तौतिवदनैः प्रथममदनादन्तकरिपोः चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया नखानामुद्योतैर्नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कदमु मे कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणं समं देवि स्कन्ध द्विपवदनपीतं स्तनयुगं तवेदं नखेदं हरतु सततं प्रस्नुतमुखं यदा लोक्या शङ्काकुलित हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति अमूते वक्षोजा वमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपति पताके मनसि नः पिबन्तौ तौ यस्मादभिदितवधू सङ्गरसिकौ कुमारावध्यापि क्रौञ्चदलनौ समारब्धा मुक्तामणि हारलतिकां कुचा भोगो बिम्बाधर रुचिभिरन्तस्य फलितां प्रतापव्यामिश्रां पुरदमयितुः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधर कन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानामजनि कमनीयः तव हितां
हरक्रोधज्वालावळिडे नवपुषा गभीरे ते नाभि सरसि कृतसङ्गो मनसि जः समुत्तस्थौ तस्मादचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावळिरिति तनुतरतरङ्गाकृति शिवे कृसे मध्ये किञ्चित् जननि तव यद्भाति सुधियां विमर्धादन्योन्यं कुचकलशयोरन्तरगतं तनुभूतं व्योमा प्रविशिदिवनाभिं कुहरिणीं स्थिरो गङ्गावर्तः स्तनमुकुलरोमावळिलता कलावालं कुण्डं कुसुमशरतेजोहुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेर्गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो तिलकसनकैस्तृच्छत इव चिरन्ते मध्यस्य त्रुटितटिनीतीरतरुणा समावस्थास्लेम्नो भवतु कुशलं शैलतनये कुचौ सद्यः सिद्ध्य थटघटितकूर्पासविधुरौ कुशन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गा दलमिति बलग्नं तनुभुवा त्रिदानद्धं देवी त्रिवलिलवली वल्लिभिरिव गुरुत्वं विस्तारं क्षितिधरपतिः पार्वती निजात् नितम्बादाचित्य त्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्बप्राग्भार स्थगयति लघुत्वं नयति च कनककदलीकाण्डपटलीम् उभाभ्यामुभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्युः प्रणति कठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विभूतकरिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्घेते विषमविसिको भाडमकृता यदग्रे दृश्यन्ते दशसरफलाः पादयुगली नकाग्रच्छद्मान सुरमकुटसाणैकनिशिताः श्रुतीनामूर्धानो ददति तव यौ शेखरतया मातः शिरसि दयया देहि चरणौ ययोः पाद्यं पशुपतिजटाजूटतटिनी ययो रक्षा लक्ष्मीररुणहरिचूडामणिरुचिः नमो वाकं ब्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयत्यत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे वृषा कृत्वा गोत्र स्खलनमदवैलक्षणमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तःशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुणा हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणं निशिचरमभागे च विशदौ वरं लक्ष्मीपात्रं
श्रियमति सृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतः चित्रं किं पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमटीकर्परतुलां कथं वा पाणिभ्यामुपयमनकाले पुरभिदा यदादायन्यस्तं दृशदि दयमानेन मनसा स्त्रीणां करकमलसङ्कोचशिशिभिः तरूणां दिव्यानाम् असत इव ते चण्डिचरणौ फलानिस्तस्त्वेभ्यः किसलयकराग्रेण ददतां भद्रां श्रियमनिसमह्नाय ददतौ श्रियमनिसमासानुसदृशीम् अमन्दं सौन्दर्य प्रकरमकरन्दं विकिरति तवस्मिन् मन्दार स्तबक सुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैषच्चरणतां पदन्यासः क्रीडा परिचयमिवारप्तु मनसः स्थलं तस्ते केलं भवनकलहं सा न जगति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणितत् चलदाचक्षाणां चरणकमलं चारुचरिते कथास्ते मञ्चत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिवः स्वच्छच्छाया कपटघटितप्रच्छदपटः त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरी शृङ्गारो रस इव दृशां दोग्धिकुतुकम् प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशदुपलशोभाकुचतटे वृषं तन्वी मध्ये मृदुरुरसिजारोह विषये जगत्रातुं शम्भोर्जयति करुणा काचिदरुणां कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिर्कर्पूरैर्मरकतकरण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडीयति नूनं तव कृते पुरारातेरन्तः पुरमसि ततस्वश्चरणयोः सपर्या मर्यादा तरलस्करणा नाम सुलभां तदा हेते नीताः शतमखमुखा सिद्धिमतुलां तव द्वारोपान्तः स्थितिभिरणिमाद्याभिरमरा कति कति भजन्ते न कवयः श्रियो देव्याः महादेवं हित्वा तव सति सतीनामचरमे कुजाभ्यामासङ्गः कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिणगृहिणीम् आगमविदो हरेः पद्मां हरसहचरीमद्रितनयां तुरीया कापि त्वं दुरतिगमधिसीममहिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्लेजनजलं प्रकृत्या मूकानामपि कारणतया कदा दत्ते वाणी मुखकमलताम्बूलरसतां सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रते पातिव्रत्यं
शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः हरानन्दाभिख्यं रसयति रसं त्वद्वचनवान् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूते चन्द्रो फलजललवैरर्घ्यरचना स्वकीयैरम्बोभिः सलिलनिधिसौहिच्यकरणं त्वदीयाभिर्वाग्भिस्तव प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूते चन्द्रो फलजललवैरर्घ्यरचना स्वकीयैरम्बोभिः सलिलनिधिसौहिच्यकरणं त्वया वाग्भिस्थ वाचां स्तुतिर्यम् निधे नित्यस्मेरे निरवधि गुणे नीति निपुणे निराधारज्ञाने नियमपरचित्तैकनिलये नियत्या निर्मुक्ते निखिलनिगमान्तस्तुतपदे निरान्तके नित्ये निगमय मदीयां स्तुतिमिमाम् श्रीमन्नारायण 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 श्रीपादमेशरणु శ్రీమన్నారాయణ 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 శ్రీపాదమే శరణు శ్రీపాదమే శరణు కమల సతీ ముఖ కమల కమలహిత కమల ప్రియ కమలేక్షణ కమల సతీ ముఖ కమల కమలహిత కమల ప్రియ కమలేక్షణ కమలాసనహిత గరుడ గమన శ్రీ కమలనాభుని పద కమలమే శరణు శ్రీమన్నారాయణ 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 శ్రీపాదమే శరణు శ్రీపాదమే శరణు सर्वकामदा सर्वमङ्गला श्रीललिता शिवज्योति सर्वकामदा పరిపాలించే జననీ అనయము మమతనగరముతో ఆడే జననీ మనసే నీవ
सर्वकार्येषु